इत्यस्माकं सूत्रार्थः आगतः। इदानीं द्वितीयोऽपि अर्थः अत्र आगच्छति। एतत् सूत्रम् अधिकारसूत्रं भवति इति मया उक्तं, पूर्वमेव उक्तम्। अतः अधिकारस्य किं भवति? उत्तरोत्तरं सम्बन्धः भवति। इत्युक्ते यावत् पर्यन्तम् अस्य अधिकारः तावत् पर्यन्तम् अस्य सम्बन्धः भवति। पुनः पूर्वत्र सिद्धम् इत्यस्य अधिकारः इत आरभ्य सम्पूर्णाम् अष्टाध्यायीं प्रति गच्छति। अतः सर्वेषु सूत्रेषु अष्टाध्याय्याः अन्तिमं यत् सूत्रम्, अष्टमाध्यायस्य चतुर्थपादस्य अन्तिमं यत् सूत्रं भवति अ अन्तिमं सूत्रं किम्? अ एतत् सूत्रपर्यन्तं पूर्वत्रासिद्धम् इत्यस्य अधिकारः गच्छति। अतः प्रतिसूत्रम् अस्य सम्बन्धः गच्छति। तो प्रतिसूत्रं सम्बन्धेन किं भवति? यथा पूर्वत्र सिद्धम् इति शास्त्रानन्तरम् अस्माकं भवति न लोपः सुप्स्वरसंज्ञा तु विधिषु कृति। तो अस्मिन् सूत्रे यदा पूर्वत्र सिद्धम् इत्यस्य सम्बन्धः भवति तदा वाक्यद्वयं भवति। एकं तु सूत्रार्थः निष्पद्यते, अपरं वाक्यं यद् भवति पूर्वत्र सिद्धम् इत्यनेन तद् ज्ञाप्यते यत् इदं च शास्त्रं पूर्वत्र सिद्धम्, इदं च शास्त्रं पूर्वत्र सिद्धम्। एवं प्रकारेण वाक्यखण्डः उत्तरोत्तरम् अन्वेति। अतः सपादसप्ताध्यायीं प्रति तु त्रिपादी असिद्धा एव, किन्तु त्रिपाद्याम् अपि पूर्वं प्रति परं शास्त्रम् असिद्धं भवति। यथा अ अ इति सूत्रे गच्छति पूर्वत्र सिद्धम् इति अ अ इति सूत्रे गच्छति तदा वदति इदं च शास्त्रं पूर्वत्र सिद्धम्, इत्युक्ते पूर्वस्मिन् कर्तव्ये असिद्धं भवति। तो पूर्वस्मिन् कर्तव्ये इदं च शास्त्रम् असिद्धं भवति, इतः पूर्वं सम्पूर्णापि अष्टाध्यायी भवति। तो अस्य अष्टाध्यायीं सम्पूर्णां प्रति असिद्धत्वम् आयाति। एवं प्रकारेण अधिकारबलेन अस्य अधिकारत्वं यदा स्वीक्रियते तदा त्रिपादिषु प्रतिशास्त्रम् अस्यान्वयः। तो यत्र यत्र एतत् सूत्रं गच्छति तदा उच्यते इदं च शास्त्रं पूर्वत्र सिद्धम्। पुनः त्रिपादिषु यत्र यत्र अस्यान्वयः, यथा इत्युक्ते कुत्रापि पश्यन्तु आनो नोट् नाद् घस्य कृपो रोल इत्यादि बहूनि सूत्राणि सन्ति त्रिपादिषु, तत्र सर्वत्र अस्य अन्वयः भवति। पुनः च उच्यते इदं च शास्त्रं पूर्वत्र सिद्धं। सो तत्तत् सूत्रे पूर्वपदेन ततः पूर्वं सम्पूर्णमपि शास्त्रं गृह्यते, सपादसप्ताध्यायी वा भवतु त्रिपादी वा भवतु। यथा पश्यामः एतत् सपादसप्ताध्यायी जाता, पुनः त्रिपादी अस्ति, त्रिपादिषु सूत्राणि सन्ति। तो अत्र गत्वा पूर्वत्र सिद्धम् इति वदति इदं च शास्त्रं पूर्वत्र सिद्धम्। तो इदं शास्त्रं पूर्वत्र सिद्धम् इत्युक्ते इदं शास्त्रं पूर्वस्मिन् कर्तव्ये असिद्धम्। तो एवं प्रकारेण अत्र पूर्वपदेन सपादसप्ताध्यायी अपि गृह्यते, पुनः त्रिपादिषु यत् यत् सूत्रम् आगतं तदपि गृह्यते। अतः उक्तं त्रिपाद्याम् अपि, त्रिपाद्याम् अपि पूर्वं प्रति इत्युक्ते पूर्वं शास्त्रं प्रति परं शास्त्रम् असिद्धं भवति। एतदर्थम् उक्तम्। इदानीम् अस्य अर्थं पश्यामः। अत्र लिखितं सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा, पुनः त्रिपाद्याम् अपि पूर्वं प्रति परं शास्त्रम् असिद्धम्। एवं प्रकारेण अस्माकम् अर्थद्वयं समागतम् अस्ति। एतत् स्पष्टं वा? कश्चन प्रश्नः अस्ति? इत्युक्ते अत्र किं नावगतं तद् वदन्तु, पुनः किं वक्तव्यम्? एषा खण्डः अवगतः खलु सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा, एषा खण्डः अवगतः खलु? एतत्तु किम् अस्ति, एतत् सूत्रस्वरूपबलेनैव एषः अर्थः आगतः अस्माकं, सूत्रस्वरूपबलेनैव सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा इति अंशः आगतः। यतोहि पूर्वपदम् अस्ति अत्र, पूर्वपरपदं नित्यसहकाङ्क्षं भवति,
पूर्व यत्र भवति तत्र पर अवश्यं भविष्यति एतदेव उच्यते नित्य साकांक्षम इत्युक्ते एका भवति चेत् अपरोपि अवश्यमेव भविष्यति अतः अपरोपि अस्ति एव अपरस्य आकांक्षा एव नित्य साकांक्षता इत्युच्यते अतः अत्र पूर्व शब्दः अस्ति तो परोपि भवत्येव इत्येतस्मात् कारणात् परपदार्थः आयाति तो पूर्व पर कस्यापेक्षया गृह्यते इति चेत् उक्तं पूर्वत्र सिद्धम् इति सापेक्षया गृह्यते पूर्वत्र सिद्धम् इति सूत्रात् पूर्वं सपाद सप्ताध्यायी भवति इत्युक्ते एकः पादः भवति अत्र अष्टाध्यायः प्रथमः अष्टमाध्यायस्य प्रथमः पादः पूर्वत्र सिद्धम् इत्यतः प्राक् भवति अतः एकः पादः पुनः सप्त अध्यायाः भवन्ति पश्यन्तु अष्टाध्याय्याम् एवं व्यवस्था अस्ति एतत् अध्यायसङ्ख्या प्रति अध्यायं पादचतुष्टयम् अस्ति एवम् अस्तु एवं पश्यामः अत्रापि पादचतुष्टयम् अस्ति सपादसप्ताध्यायी मध्ये एतावान् अंशः आगच्छति पुनः त्रिपादिमध्ये एतावान् अंशः आगच्छति पूर्वत्र सिद्धं च अष्टमाध्यायस्य द्वितीय पादस्य प्रथमं सूत्रमस्ति पूर्वत्र सिद्धम् अतः इतः परं यदस्ति तत् त्रिपादि इत्युच्यते इतः पूर्वं यदस्ति तत् सपादसप्ताध्यायी इत्युच्यते अतः पूर्वस्मिन् कर्तव्ये परमसिद्धम् इत्युक्ते पूर्वस्मिन् सपादसप्ताध्यायी कर्तव्ये परं त्रिपादिशास्त्रम् असिद्धम् एवं प्रकारेण प्रथमः अर्थः पुनः द्वितीयार्थः कथं तु अस्य अधिकारः चलति अयम् अधिकारसूत्रम् अस्ति इदं तु उत्तरोत्तरं सम्बध्यते द्वितीयपादे पश्यन्तु एकमेव सूत्रं तु नास्ति द्वितीयं तृतीयं चतुर्थं पञ्चमं षष्ठम् एवमेव अत्रापि बहूनि सूत्राणि अत्रापि बहूनि प्रतिसूत्रम् एतत् पूर्वत्र सिद्धं गच्छति पुनः वदति इदं च शास्त्रं पूर्वत्र सिद्धम् इदं च शास्त्रं पूर्वत्र सिद्धम् इदं च शास्त्रं पूर्वत्र सिद्धं तु यदा त्रिपादिषु एतत् शास्त्रं गच्छति इत्युक्ते यदा अत्र गच्छति इदं च शास्त्रं पूर्वत्र सिद्धं तु सपादसप्ताध्यायी अपि गृह्यते प्रथमं सूत्रमपि गृह्यते तृतीये यदा गच्छति इदं च शास्त्रं पूर्वत्र सिद्धं तु सपादसप्ताध्यायी अपि गृह्यते प्रथमं द्वितीयं सूत्रं च गृह्यते एवं प्रकारेण त्रिपादिषु यदि पश्यामः तु त्रिपाद्यामपि पूर्वं प्रति पूर्वपूर्वत्रिपादिशास्त्रं प्रति परत्रिपादिशास्त्रस्य असिद्धत्वम् आयाति इदानीं स्पष्टं वा स्पष्टं खलु आम् अस्तु अग्रे चलामः इदानीमस्य उदाहरणं पश्यामः अस्य उदाहरणं ग्रन्थे अस्य उदाहरणमस्ति पश्यामः हरे दृश्यते खलु एतत् अद्य तु दृश्यते खलु अहम् उदाहरणं पश्यामः हरे पुनः इह यथा वयं प्रयोगं कुर्मः सर्वे माइक म्यूट् कुर्वन्तु कृपया हरे इह इति प्रयोगः भवति यथा हरे आम् हरे इति सम्बोधनस्य प्रथमान्तं पदं सम्बोधनं पदम् अस्ति खलु पुनः इह इह इत्युक्ते यथा वयं वदामः हे हरे पूजाक्रमे पूजनक्रमे अस्माभिः उच्यते हे हरे इह आगच्छ इह तिष्ठ स एव प्रयोगः अस्ति अयं हरे इह हे हरे इह आगच्छ इति अस्य अर्थः अवगन्तव्यः तु हरे इति सम्बोधनपदमस्ति इह इति पदमस्ति एतदनन्तरम् अत्र अन्तिमः वर्णः कः शीघ्रं वदन्तु अत्र अन्तिमः वर्णः एकारः पुनः अत्र आदिवर्णः कः इकारः अत्र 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 कस्य सूत्रस्य विषयः अस्ति आम् एचो अयवायावः तेन कस्य स्थाने कः आदेशः क्रियते एचो अयवायावः आम् एकारस्य स्थाने अयादेशः तु अयादेशः जातः अस्माकम् अस्तु पुनः पश्यामः अत्र किम् अस्ति ह अस्ति पुनः र अस्ति पुनः इह
एकवारं तु एतदेव रूपं निष्पन्नं भविष्यति हर इह हर इह एकं रूपं एतद् भविष्यति पुनः अपरं किं भविष्यति अत्र किं सूत्रम् आयास्यति पुनः एतद् एकं पदमस्ति अत्र पदान्तयकारः अस्ति लोपशाकल्यस्य यतोहि अवर्णपूर्वकपदान्तयकारः अस्ति खलु अतः लोपशाकल्यस्य इत्यस्य विषयः आयाति पुनः अश प्रत्याहारस्थवर्णः अस्ति वा इकारः इकारः आगच्छति खलु तो अवर्णपूर्वकपदान्तयकारात् अश प्रत्याहारस्थवर्णः परे अस्ति अतः अस्य यकारस्य लोपः भविष्यति केन लोपशाकल्यस्य इत्येव अस्तु लोपशाकल्यस्य इति अष्टमाध्यायस्य तृतीयपादस्य सूत्रमस्ति पुनः पश्यन्तु अत्र किं रूपं जातं तो हर इह इति रूपं जातम् इदानीम् अत्र अकारः अस्ति अत्र च इकारः अस्ति अत्र कश्चन काचित् सन्देहः भवेद् वा कस्य विषयः आम् गुणसन्देहः विषयः गुणसन्देहः केन सूत्रेण क्रियते अदेङ्गुणः न वक्तव्यम् आद्गुणः इत्यनेन क्रियते तो आद्गुणः इत्यस्य अत्र विषयः अस्ति इदानीम् आद्गुणः इत्यस्य सङ्ख्यां वयं दृष्टवन्तः आसन् षष्ठमाध्यायस्य सूत्रं तद् भवति प्रथमपादस्य प्रायः तो आद्गुणः इति सूत्रस्य विषयः तु इदानीं यदा आद्गुणः इति सूत्रम् आगच्छति तदा लोपशाकल्यस्य लोपशाकल्यस्य इति तृतीय त्रिपादिशास्त्रमस्ति खलु अतः सपादसप्त एतद् आद्गुणः सपादसप्ताध्यायेषु आगच्छति आद्गुणः आगच्छति खलु तु सपादसप्ताध्याये एतद् अस्ति सपादसप्ताध्याये अस्ति पुनः एतत् त्रिपादिषु आगच्छति वा लोपशाकल्यस्य अस्तु तो एतत् त्रिपादिशास्त्रम् अस्ति अस्तु तु पूर्वत्र सिद्धमिति सूत्रेण किम् उच्यते सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा इत्युक्ते त्रिपादिकृतं कार्यम् असिद्धं भवति अतः आद्गुणे यदा आगच्छति तु लोपशाकल्यस्य इति शास्त्रं न पश्यति इति शास्त्रस्य प्रवृत्तिः जाता तथापि आद्गुण इति सूत्रदृष्ट्या तस्य असिद्धत्वं भवति इत्युक्ते तत् सिद्धं न भवति अतः आद्गुण इति सूत्रेण अत्र यकारोऽपि दृश्यते अतः तत्र गुणः न कर्तुं शक्यते यतोहि आद्गुणः इति सूत्रम् अकारानन्तरम् इकारम् अपेक्षते किन्तु आद्गुणः इति सूत्रदृष्ट्या अत्र यकारोऽपि अस्ति अस्तु अतः आद्गुणः इत्यस्य प्रवृत्तिः न भवति यद्यपि वस्तुतः अत्र यकारः नास्ति यकारस्य लोपः जातः किन्तु त्रिपादिशास्त्रेण सः लोपः कृतः इति कारणात् सपादसप्ताध्यायीशास्त्रदृष्ट्या तस्य असिद्धत्वं भवति इत्युक्ते तेन कृतं कार्यं सपादसप्ताध्यायस्थशास्त्रं न पश्यति अतः लोपशाकल्यस्य इति सूत्रेण यत् कार्यं कृतं तत् आद्गुणः इति सूत्रं न पश्यति तु लोपशाकल्यस्य इत्यनेन किं कार्यं कृतम् आसीत् यलोपः कृतः आसीत् अतः आद्गुणः इति सूत्रं यलोपं न पश्यति अतः तत्र यकारः दृश्यते तेन तर्हि यकारः अस्ति मन्ये अतः आद्गुणः इति सूत्रं न प्रवर्तते एवं प्रकारेण हरे इह इत्यस्य रूपद्वयं भवति एकं हर इह इति अपरं च हर इह इति एतदेव उदाहरणम् अस्माकं ग्रन्थे अस्ति यदि पश्यन्ति चेत् अत्र द्रष्टुं शक्यते हर इह पुनः हर इह अपरम् उदाहरणम् अत्र आगच्छति विष्णो इह यथा हरे इह अस्ति खलु इदानीं विष्णो इह विष्णो
इह अत्र कः आदेशः वदन्तु अवादेशः केन एचो अयायाव इति सूत्रेण ओकारस्य स्थाने अवादेशः अतः विष्णा पुनः अव पुनः इह इत्येवम् अस्ति खलु स्थितिः एतत् अस्माकं पदम् आसीत् एतत् पदं च तो इदानीं पदान्तावकारः अस्ति खलु पदान्तः अस्ति खलु अवर्णपूर्वकोऽपि अस्ति पुनः अशिपरि अपि वर्तते अयम् अश् अस्ति खलु अस्ति अवर्णपूर्वकवकारः अस्ति अतः अस्य वकारस्य लोपः भविष्यति केन सूत्रेण लोपः जातस्य अस्तु तो एवं प्रकारेण अस्य लोपः भवति एकस्मिन् पक्षे विष्णविह इत्यपि रूपं भवति यतो हि लोपशाकल्यस्य इत्यनेन वैकल्पिकत्वम् आगतम् आसीत् लोपस्य इति अस्माभिः पठितं यः तु एकस्मिन् पक्षे विष्णविह विष्णा पुनः एतत् सम्पूर्णं मेलयामः चेत् विह विष्णविह इति रूपम् आयाति अपरस्मिन् पक्षे यदा लोपः भवति तदा विष्ण इह इति रूपम् आयाति इदानीं पुनरपि अत्र आद्गुण इत्यस्य प्रसङ्गः भवति किन्तु लोपशाकल्यस्य इत्यनेन कृतं कार्यम् आद्गुण इति सूत्रदृष्ट्या असिद्धम् अस्ति एतस्मात् कारणात् अत्र गुणः न भवति अत्र मध्ये आद्गुणः इति सूत्रेण कः वर्णः दृश्यते वकारः दृश्यते अतः आद्गुणः इति न प्रवर्तते स्पष्टं वा स्पष्टं खलु अग्रे चलामः इदानीम् इतः परं पूर्वत्र सिद्धम् इति अधिकारानन्तरम् अस्माकं वृद्धिसन्देहप्रकरणम् आयाति कस्य सन्देहप्रकरणम् आयाति वृद्धिसन्देह पूर्वम् अस्माभिः गुणसन्धि पठिता खलु गुणसंज्ञा कस्य कस्य भवति अस्तु अदेगुणः इति सूत्रेण अ ए ओ इत्येतेषां गुणसंज्ञा भवति तथैव यथा अदेगुणः इति सूत्रं गुणसंज्ञा विधायकं तथैव वृत्तिरादेच् वृत्तिरादेच् किं सूत्रमस्ति वृत्तिरादेच् इति वृद्धिसंज्ञा विधायकं सूत्रं भवति कीदृशं सूत्रमिदं वृद्धिसंज्ञा विधायकम् आम् तर्हि किं सूत्रं संज्ञासूत्रम् अस्ति एतत् अस्तु एतत् सन्धिविधायकं सूत्रं नास्ति अपि तु संज्ञासूत्रम् अस्ति पुनः वृद्धिरादेच् इत्यस्य विषये एकः अपरूपी विशेषविषयः अयम् अस्ति यत् एतत् सूत्रम् अष्टाध्याय्याः प्रथमं सूत्रं भवति वृद्धिरादैच् इत्येव सूत्रम् अष्टाध्याय्याः प्रथमं सूत्रं प्रथमाध्यायस्य प्रथमपादस्य प्रथमं सूत्रमिदम् अतः विशिष्टं सूत्रमिदम् एतत् स्मर्तव्यं यत् अयम् एतदेव सूत्रम् अष्टाध्याय्याः आदिमं सूत्रम् अस्ति महर्षिणा पाणिनिना सर्वादौ वृद्धिरादैच् इति सूत्रम् एव उच्चारितं वर्तते तो एतत् सूत्रं कीदृशम् अस्ति संज्ञासूत्रम् अस्ति संज्ञासूत्रेषु अस्माभिः किं किं विषयद्वयं विचार्यते संज्ञासूत्रो मे हम किं दो चीजो को देखते हैं आम् एका संज्ञा भवति अपरं च संज्ञी भवति तो संज्ञा संज्ञीयं पूर्वं पदच्छेदं पश्यामः अत्र पदद्वयम् अस्ति वृद्धिः इति एकं पदम् पुनः आदैच् आदैच् इति द्वितीयं पदम् वृद्धिः इति एकं पदम् आदैच् इति द्वितीयं पदम् वृद्धिः अस्माकं संज्ञा अस्ति वृद्धिः का
संज्ञा आर्णिच च अस्माकं संघी भवति। अस्तु आदिच इति पदं पुनः एतत् समस्तं पदमस्ति। कीदृशं पदमिदं? समस्तं पदमस्ति। अत्र आत् च ऐच् च एतत् आदिच आदिच अत्र कः समासः अस्ति? द्वन्द्वसमासः अस्ति खलु? द्वन्द्वसमासः आम्। अत्र इतरेतरयुगद्वन्द्वः अथवा समाहारद्वन्द्वः कथम्? ऐच् ऐच् इति प्रथमान्तं पदम्। आदैच् इति प्रथमान्तं पदम्। इदानीं वदन्तु अत्र इतरेतरयुगद्वन्द्वसमाहारः वा? आम् समाहारद्वन्द्व अस्ति अत्र। किमर्थं? यतोहि अत्र पदार्थं वक्तुं वचनं नागच्छति, एकवचनमेव अस्ति। अतः आदैच् इति समाहारद्वन्द्वात्मकं पदमस्ति। पुनः आत् इत्यत्र तपरकरणम् अस्ति। आत् इति पञ्चम्यन्तं पदं नास्ति, अपि तु अत्र तपरकरणम् अस्ति। अस्तु आत् पुनः ऐच् इति अस्ति खलु, अतः तपरः मध्ये आगच्छति। पश्यामः एतत् एवम् अस्ति खलु, आत् पुनः ऐच्। ऐच् इत्यत्र कः कः वर्णः आगच्छति? ऐच् प्रत्याहारे कः कः वर्णः? आम् सत्यम्। तो ऐ औ इति लेखितुं शक्यते अत्र। अस्तु इदानीं पश्यामः अयं तकारो तपरः वर्तते। तपरः द्विधा अस्माभिः गृह्यते खलु, तः परो यस्मात् स तपरः, पुनः तात् परश्च तपरः। तो अयमपि तपरः अस्ति, पुनः अयमपि तपरः अस्ति। अत्र किं सूत्रम् आगच्छति? तपरः यत्र भवति तत्र किं सूत्रम् आगच्छति? आम् तपरस्तत्कालस्य। तु तपरस्तत्कालस्य इति सूत्रेण समकालस्यैव वृद्धिसंज्ञा क्रियते, यतोहि अत्र तपरकरणम् अस्ति। अतः तपरस्तत्कालस्य इति सूत्रम् आगच्छति। पुनः वदति अयम् आकारः एकारः औकारश्च समकालस्यैव बोधकः। अतः दीर्घ आकारस्य पुनः दीर्घ ऐकारस्य दीर्घ औकारस्य च वृद्धिसंज्ञा भवति। एवं प्रकारेण वृद्धिसंज्ञा केषां जाता? आ ऐ पुनः औ इत्येतेषां वृद्धिसंज्ञा जाता। स्पष्टं खलु? स्पष्टमस्ति वा? अस्तु अग्रे चलामः। इदानीं वृद्धिसंज्ञायाः यत्र प्रयोगः सन्धिकार्ये तत् सूत्रम् आगच्छति। इदानीं सन्धिविधायकं सूत्रम् आगच्छति। किं च तत् सूत्रम्? आम् वृद्धिरेचि। वृद्धिरेचि इति सूत्रम् आगच्छति। वृद्धिरेचि अत्रापि पदद्वयम् अस्ति, वृद्धिर् इति एकं पदं, पुनः एच् इति अपरं पदम्। एच् इत्यत्र का विभक्तिः अस्ति? आम् सप्तमी विभक्तिः अस्ति, सप्तम्येकवचनान्तम् इदम्। अतः वृद्धिः इति प्रथमान्तं पदमस्ति खलु, पुनः सन्धिविधायकेषु सूत्रेषु अस्माभिः अंशत्रयं विचार्यते। एकः आदेशः, अपरं निमित्तं, पुनः स्थानी इति अंशत्रयम् अस्माभिः विचार्यते खलु। तो अत्र अंशद्वयं तु अस्माभिः दृश्यते। एचि इति कीदृशं पदम्? आदेशं वा स्थानी वा निमित्तं वा? अस्तु निमित्तम् अस्ति। कथम्?
आम सामान्येन तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रबलेन अस्माभिः एतद् उच्यते यत् व्याकरणशास्त्रे प्रायः सप्तम्यन्तं पदं निमित्तबोधकं भवति अतः एतत् पदं निमित्तबोधकं पदमस्ति निमित्तमिदं इदानीं वृद्धि इति प्रथमान्तं पदम् तो अयम आदेशः वा स्थानी वा आदेशः अस्ति यतो हि प्रथमान्तं पदम् आदेशः भवति प्रायेण इति मया उक्तम् आसीत् अतः अयम आदेशः पुनः अस्माभिः स्थानिज्ञानम् इदानीं यावत् न जायमानम् अस्ति तो सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं भवति अतः अत्र आदुगुणः आदुगुणः इति सूत्रं पठितं खलु अस्माभिः आदुगुणः इति सूत्रेण आत् इत्यस्य अनुवृत्तिः आयाति आत् अस्तु तत्र आदुगुणः इत्यत्र तपनकरणम् अस्ति वा पञ्चम्यन्तं पदम् अस्ति आम् सत्यं पञ्चम्यन्तं पदमिदम् पञ्चम्यन्तं पदमस्ति अतः सूत्रार्थ पञ्चम्यन्तं पदं दृष्ट्वा का परिभाषा आगच्छति आम् सत्यं तस्माद् इत्युत्तरस्य अतः आत् परे इत्यर्थः आयाति आत् परे ने आत् यस्य पूर्वे वर्तते इत्युक्ते आत् इत्यतः परे यद् अस्ति तस्य कार्यं भवति तो अस्यार्थः आगच्छति आत् अवर्णात् आत् इति तपनकरणं नास्ति अतः आत् इत्यस्य कः अर्थः लभ्यते अवर्णात् अस्तु अवर्णात् पुनः एचि एचि अस्ति खलु इत्युक्ते एचि परे एच् प्रत्याहारस्थ वर्णे परे एच् इत्यस्यैव अर्थः आगच्छति एच् परे अस्तु तो एच् इत्यत्र ए ओ आगच्छति खलु ए ओ ऐ औ आम् ए ओ ऐ औ इति सम्पूर्णम् आगच्छति अस्तु परे इति वक्तुं शक्यते पुनः अत्रापि यथा आदुगुणः इत्यत्र एकः पूर्वपरयो इत्यस्याधिकारः आसीत् तथैव अत्रापि एकः पूर्वपरयोः इत्यस्याधिकारः आगच्छति अस्तु अस्य अधिकारः आगच्छति अतः इतः पूर्वपरयोः पुनः एकः इति पदद्वयम् अत्र सम्बध्यते तु अवर्णात् एचि परे पूर्वपरयोः पूर्वपरयोः इति स्थानिना सम्बध्यते एतत् स्थानिसम्बद्धं भवति पुनः एतत् आदेशसम्बद्धं भवति अस्तु एवं प्रकारेण सूत्रार्थः भवति अवर्णात् एचि परे पूर्वपदयोः स्थाने इत्युक्ते अनयोः स्थाने तो एतत् द्वयमपि पूर्वं परं च अस्माकं स्थाने भवति अत्र अवर्णपरकम् एच् प्रत्याहार इत्युक्ते पूर्वपरस्थाने द्वयम् अत्र अस्माकं भवति पुनः आदेशः एकः एव भवति यथा गुणः गुणसन्धौ आसीत् तथैव वृत्तिसन्धौ अपि तथैव स्थाने द्वयं पुनः द्वयोः स्थान्योः स्थाने एकः आदेशः तु अनयोः स्थाने पूर्वपरयोः स्थाने एकः वृद्धिः आदेशः भवति एकः वृद्धिः अस्तु वृद्धिः एका वृद्धिः भवति एवं प्रकारेण
अस्माकं सूत्रस्य स्थितिः अत्र उत्पद्यते। अस्य स्थितिं पश्यामः चेत् एतावता स्पष्टं वा? आम्, अस्य स्थितिं पश्यामः चेत् अवर्णात् अस्ति, अवर्णः भवतु। अवर्णे दीर्घोपि आगच्छति, प्लुत अपि आगच्छति। प्लुत इत्यस्य प्रयोगः न दृश्यते, अतः सामान्येन ह्रस्वदीर्घयोः उल्लेखः क्रियते। पुनः ए भवतु, ओ भवतु, ऐ भवतु, औ वा भवतु, एतेषां स्थाने पुनः एकः वृद्धिः भवति। अस्तु, पुनः अत्र पश्यामः अ ए इत्यनयोः स्थाने अस्माकं पार्श्वे वृद्धित्रयम् अस्ति, पुनः स्थाने अस्माकं पार्श्वे एवं प्रकारेण बहूनि भवन्ति। एकम् एतद् भवितुम् अर्हति, पुनः द्वितीयम् एतद् भवितुम् अर्हति, तृतीयम् एतद् भवितुम् अर्हति, चतुर्थम् एतद् भवितुम् अर्हति। एवं प्रकारेण स्थाने चतुष्टयं, पुनः आकारानन्तरम् एकारः, एतदपि भवितुम् अर्हति। एवं प्रकारेण अस्माकं सामान्येन वदामः चेत् अष्टौ स्थाने सम्भवति। पुनः आदेशत्रयमेव, अतः अत्र आदेशस्य पुनः स्थानिनः संख्या समाना नास्ति, अतः किं सूत्रम् अत्र आगच्छेत्? आदेशनिश्चयाय। आम्, स्थानेतरतमः, तेन अस्माकम् आन्तर्यमेलनं करणीयम्। कस्य स्थाने कः आदेशः भवतु इति अस्माकम् आन्तर्यमेलनेन ज्ञातव्यं भविष्यति। तो पश्यामः आकारस्य उच्चारणस्थानं किम्। कण्ठः। पुनः ऐकारस्य उच्चारणस्थानं किम्? कण्ठतालु। ओकारस्य किम्? ओकारस्य कण्ठोष्ठम्। अस्तु, इदानीं पश्यामः, एकम् उदाहरणं स्वीकुर्मः। अस्माकम् उदाहरणम् अत्र दत्तमस्ति, कृष्णैकत्वम्। कृष्ण पुनः एकत्वम्। अस्तु, अत्र अन्तिमः वर्णः कः? अत्र अकारः। अत्र आदिवर्णः कः? एकारः। अकारस्य उच्चारणस्थानं किम्? कण्ठः। पुनः अस्य एकारस्य उच्चारणस्थानं किम्? कण्ठतालु। पुनः अवर्णात् एच् परि अस्ति खलु? आम्, अवर्णात् एच् परे अपि अस्ति, अतः अनयोः स्थाने वृद्धिः करणीया। पुनः एतेषु कः वृद्धिस्थान, कस्य वृद्धिस्थानं समानम् अस्ति, वदन्तु स्वयमेव। का वृद्धिः? ऐकार, यतोहि अत्र कण्ठतालु इति उच्चारणस्थानं लब्धं वा? कण्ठः कण्ठः, पुनः तालु, तु कण्ठतालु लब्धः, अतः कण्ठतालुस्थानीयम् ऐकारः अत्र विधीयते। अस्तु, तो रूपं भवति कृष्णैकत्वम् इति। किं रूपं भवति? कृष्णैकत्वम् इति। अस्तु, एवं प्रकारेण अत्र वृद्धिसन्धिः जाता। पुनः द्वितीयम् उदाहरणं पश्यामः। अस्तु, पूर्वम् एकं विषयं चर्चयामि, पुनः उदाहरणानि चर्चयिष्यन्ते। पश्यन्तु, इदानीम् अस्माभिः दृष्टम् आद्गुण इति सूत्रेण किं क्रियते? अवर्णात्, अवर्णेन अष्टादशग्राह्यः खलु, अवर्णात् अचि परे, अचि प्रत्याहारे के के वर्णाः आगच्छन्ति, शीघ्रं वदन्तु।
रिल रि ए ओ ऐ औ अस्तु। तो अत्र आदगुणः इति सूत्रेण उच्यते आदगुणः इति सूत्रेण उच्यते अवर्णात् अचि परे पूर्वपदयोः स्थाने गुणः आदेशः भवति इति आदगुणः इत्यनेन उच्यते। पुनः वृद्धिरेचि इति किं वदति अवर्णात् एचि परे एचि इति अचि प्रत्याहारे आयाति वा आयाति खलु कुतः इतः अस्तु एचि परे गुणः आदेशः क्रियते खलु वृद्धि आदेशः क्रियते इदानीं पश्यामः आदगुणः इत्यत्र सम्पूर्णोऽपि विषयः पुनः वृद्धिरेचि इत्यस्य एतावान् एव विषयः। तो यदि अवर्णात् एकारे परेपि गुणः एव भविष्यति तर्हि वृद्धेः अवकाशः न भवति इत्युक्ते वृद्धिविधानाय स्थानं न भवति। किन्तु यदि अवर्णात् एकारे परे वयं वृद्धिं कुर्मः ओकारे परे ऐकारे परे औकारे वा परे वृद्धिं कुर्मः तर्हि गुणस्य कृते स्थानम् अवशिष्टमस्ति। एतस्य चर्चा अनन्तरं करिष्यते किन्तु इदानीं तावत् एतद् अवगच्छन्तु एतावान् स्थानम् एतावत् स्थानं गुणस्य कृते अवशिष्टम् अस्ति अवगतं खलु। अगर हम अच प्रत्याहार में सभी वर्णों के परे रहने पर गुण आदेश करते हैं तो वृद्धि के लिए कोई स्थान नहीं रह जाता क्योंकि एच प्रत्याहार भी अच के अनंतर ही अंदर ही आता है। किंतु अगर हम एच प्रत्याहार के परे वृद्धि करते हैं तो गुण के लिए इतने सारे स्थान हमारे पास अवशिष्ट हैं। अतः यदि अच प्रत्याहारस्थ संपूर्णे वर्णे परे वृद्धि गुणा विधीयते तर्हि वृद्धि निरवकाशा भविष्यति। वृद्धि कीदृशी भविष्यति निरवकाशा वृद्धि भविष्यति। निरवकाश यस्य स्थानं न भवति यस्य कृते किमपि स्थानं न अवशिष्टं सा एव विधिः निरवकाशा विधिः उच्यते। कीदृशी उच्यते निरवकाशा विधिः उच्यते निरवकाशः विधिः उच्यते। अस्तु यस्य कृते स्थानम् अवशिष्टं न भवति। अतः यदि अच प्रत्याहारे सम्पूर्णे परे गुणः विधीयते तर्हि वृद्धिः निरवकाशः विधिः भवति। अस्तु अतः अयमेव निरवकाशः विधिः। किन्तु वृद्धिः यदा एच प्रत्याहारे परे विधीयते तर्हि आदगुणस्य आदगुणः इति सूत्रस्य कृते एतावान् अवकाशः अस्ति गुणस्य कृते अवकाशः अस्ति इत्युक्ते स्थानम् अवशिष्टम् अस्ति इति सामान्येन अवगन्तुं शक्यते। अतः इयं वृद्धिः गुणस्य अपवादः भवति। किं भवति वृद्धिः गुणस्य अपवादः भवति। अपवादस्य परिभाषा एव अस्ति निरवकाशो विधिरपवादः। अपवादस्य का परिभाषा पश्यामः। अत्र गुणः अस्ति गुणः अस्ति वृद्धिः अस्ति एतेषु निरवकाशः कः भविष्यति निरवकाशः कः भविष्यति वृद्धिः। कथं यतोहि यदि अच प्रत्याहारे सम्पूर्णे परे गुणः एव विधीयते तर्हि वृद्धिविधानाय किमपि स्थानम् अवशिष्टं न भवति अतः वृद्धिः भविष्यति निरवकाशा निरवकाशः इत्युक्ते यस्य कृते स्थानं क्वापि न भवति।
पुनः निरवकाश या विधिः भवति स एव अपवादपदेन उच्यते। निरवकाशो विधिः अपवादः। विधि निरवकाश विधि भविष्य अस्व कृते निरवकाश विधि कृते अपवाद शब्द प्रयुज्य। अस्त अपवाद निरवकाश विधि अपवाद शब्देन व्याकरण शास्त्रे उच्यते। अतः वृद्धि अपवाद अस्त। वृद्धि अपवाद अस्त। कस्य अपवाद? गुणस्य अपवाद। गुणस्य अपवादः अस्ति खलु। यतो हि गुणे गुणं कुर्मः चेत् वृद्धि निरवकाशः भवति। अतः निरवकाशः एव विधि अपवादत्वेन उच्यते। यदा अस्य अपवादं स्वीकुर्मः, जब इसका हम अपवादत्व ले लेते हैं, तर्हि एतद् आयाति यत् एच स्थाने तु वृद्धि एव भविष्यति, गुणः न भविष्यति। अतः अस्मिन् स्थले वृद्धिः गुणस्य अपवादः भवति। यद्यपि अत्र गुणः प्राप्तः, किन्तु एच प्रत्याहारे परे गुणः न भवति, वृद्धिः एव भवति। एतद् विधानम् एव अपवादत्वम् उच्यते। एतद् अपवादत्वं च निरवकाशविधिना क्रियते। निरवकाशविधिः अपवाद को उत्पन्न करती है। अतः निरवकाशविधिः अपवादः इति उच्यते शास्त्रे। कि एतत् वृद्धिना इदम् उच्यते, वृद्धिशास्त्र के द्वारा इदानीम् उच्यते, यत्र एच प्रत्याहारे परे वृद्धिः एव भविष्यति, गुणः न भविष्यति। यतो हि यदि अत्रापि वृद्धिः भविष्यति चेत् मत्कृते स्थानमेव नास्ति, अतः अत्र तु अहमेव प्रवर्तिष्यामि। अस्तु, अतः वृद्धिः अपवादः भवति। कस्य अपवादः? गुणस्य अपवादः। गुणस्य अपवादः इत्येव उच्यते गुणापवादः। गुणापवादः एतदेव ग्रन्थे लिखितम् अस्माकम्। आत् एचि परे वृद्धिरेचि इति सूत्रं पश्यामः चेत् अस्य अर्थक्रमे लिखितम्, आत् एचि परे वृद्धिरेकादेशः स्यात्। पुनः लिखितं गुणापवादः। एतदर्थम् एव लिखितं गुणापवादः इति। वृद्धिस्थलेपि गुणस्य प्राप्तिः अस्ति, किन्तु यदि तत्रापि गुणः भविष्यति तर्हि वृद्धिविधानाय क्वापि स्थानम् अवशिष्टं न भवति। अतः एच प्रत्याहारे परे तु गुण वृद्धिः एव भविष्यति, गुणः न भविष्यति। अतः गुणापवादः वृद्धिः इति। स्पष्टं खलु? कश्चन प्रश्नः अस्ति? एवं प्रकारेण अस्माभिः दृष्टम्, अत्र अवर्णः अस्ति, पुनः अकारस्य अपरा कथा, अतः अकारः इदानीं न स्वीक्रियते। अस्तु, अकारस्य चर्चां वयम् अनन्तरं करिष्यामः। तो ई ऊ री ऋ यदा भवति तदा गुणः भविष्यति। पुनः अवर्णानन्तरम् ए ओ ऐ औ यदा भवति तदा द्वयोः स्थाने वृद्धिः भविष्यति। अस्तु, अत्र कदापि संशयः न धरणीयः। अवर्णात् अचि परे इति सामान्येन वयं सर्वथा स्मरामः चेत् अवर्णात् एकारे परे गुणः न करणीयः कदापि, किन्तु आद्गुणः इत्यपि स्मर्तव्यं वृद्धिरेचि सहैव स्मरणीयः, यत् एचि परे तु वृद्धिः एव भविष्यति। एच प्रत्याहारं त्यक्त्वा अच् प्रत्याहारे ये ये वर्णाः सन्ति तत्परे एव गुणविधानं भविष्यति इति अस्माभिः अवधेयम्। पुनः अस्य उदाहरणानि पश्यामः यत् अवशिष्टम् अस्ति। अत्र उदाहरणं दत्तम् अस्ति, अस्माभिः कृष्णैकत्वं कृतं खलु। गङ्गौघः, गङ्गौघः गङ्गा, पुनः ओघः, ओघः इत्यस्य अर्थः भवति जलप्रवाहः। गङ्गायाः ओघः तु गङ्गौघ, गङ्गा ओघः।
अत्र आकारः अस्ति पुनः अत्र ओकारः वर्तते द्वयोः स्थाने कः वृद्धिः कथम कथम वृद्धिरेचि आम वृद्धिरेचि इति सूत्रेण भविष्यति किन्तु आ ओ इत्यनयोः स्थाने ऐकारः किमर्थं न जातः आम सत्यम् तो अस्य कंठोष्ठम उच्चारण स्थानम् अस्ति पुनः औकारस्य अपि कंठोष्ठम् अतः औकारः एव अत्र आदेशः एवं प्रकारेण गंगौघः इति रूपं निष्पद्यते किं रूपं भवति गंगौघः गंगौघः अस्तु पुनः उदाहरणम् अस्ति देवैश्वर्यम् देव पुनः ऐश्वर्यम् अत्र वदन्तु किं भवेत् देवैश्वर्यम् अस्तु ऐकारः वृद्धे जातः तथैव पुनः कृष्णौत्कण्ठ्यम् कृष्ण पुनः औत्कण्ठ्यम् अस्तु औत्कण्ठ्यम् अत्र अ औ अस्ति तर्हि औकारः वृद्धिः कृष्णौत्कण्ठ्यम् इति रूपं निष्पद्यते एवं प्रकारेण आत् एचि परे वृद्धि एकादेशः भवति इति अस्माकं वृद्धिसन्धिः अद्य प्रायः समयः समाप्तः श्वः पुनः अस्माभिः अपरं सूत्रं पठिष्यते एत्ये धत्यूक्षु इति तत्र कः विशेषः कश्च पदच्छेदः कश्च सूत्रार्थः इति अस्माभिः ज्ञास्यते अद्य मया अस्य वृद्धिसन्देह अभ्यासान् प्रेषयिष्यन्ते तत् कृत्वा कृपया यच्छन्तु।